अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीजी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। साइप्रस देशस्य राष्ट्रपतेः निकोस क्रिस्टोडोलाइड्स इत्यसौ चतुर्दिवसीयायां भारतयात्रायां नवदिल्ल्याम् अद्य प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिलेत् असौ। वाणिज्य निवेश रक्षा प्रविधि इत्यादिषु विषयेषु नेतृद्वयमध्ये स्यात् मन्त्रणा। उत्तरप्रदेशे अद्य प्रभृति जनगणनायाः प्रथमचरणस्य समारम्भः। जून मासस्य 20 दिनाङ्कं यावत् जनगणना कर्मणि तत्पराः प्रतिगृहं गत्वा गृहाणाम् अथ सम्बद्ध सौविध्यगत सूचनानां कुर्युः संग्रहणम्। देशस्य अनेक राज्यानि प्रबलतर निदाघलहर्याः प्रकोपे दृश्यमानानि। उत्तरप्रदेशे तापमानाङ्कनम् अत्यधिकम् अनुभूतं जातम्। विशेषतः बुन्देलखण्ड क्षेत्रे अत्यधिक तापमानेन जनाः पर्याकुलाः दृष्टाः। आगामि दिवसेषु अपि न अल्पायितः स्यात् निदाघलहर्याः प्रकोपः। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य ईरान देशं विरुध्य कठोराचरणम् उक्तवान् असौ। संयुक्त राज्य अमेरिका देशः ईरान देशे परमाणु विस्फोटकस्य निर्माणार्थं सहमतिं नैव प्रयच्छेदिति। संवर्धितस्य यूरेनियम इत्येतस्य संग्रहण नाशार्थमपि तेन ईरान देशः सञ्चेतितः। अथ भारतस्य बैडमिंटन क्रीडिका अस्मिता इत्यसौ मलेशिया ओपन बैडमिंटन टूर्नामेंट इत्येतस्याः प्रतियोगितायाः प्रागुपान्त्यचक्रे प्रविष्टा जाता। प्रागुपान्त्यचक्रे मलेशिया देशस्य गोह चिन वेई इत्येताम् असौ पराजितवती। साम्प्रतं वार्ताः विस्तृतीकृताः। पश्चिमैशियावर्ति संकटक्रमिके काले यत्र विश्वं तैलखाद्यपदार्थानां मूल्यानि आधिक्येन प्रवर्धमानानि तत्रैव भारतेन वैश्विके परिदृश्ये एवं कूटनीतिकः सुस्पष्टः सर्वतः प्रशस्तः च पदक्षेपः विहितः यस्य प्रतिध्वनिः सुदीर्घकालं यावत् सर्वैः विश्रुतः स्यात्। वस्तुतः प्रधानमंत्री नरेन्द्र मोदी संयुक्त अरब अमीरात नेदरलैंड्स स्वीडन नॉर्वे इटली इत्येतेषां 5 देशानाम् ऐतिहासिकीं यात्रां सम्पाद्य ह्यः स्वदेशं प्रत्यावर्तितवान्। तदीया यात्रा एषा न केवलं द्विपक्षस्तरीय मेलनं यावदेव सीमितमासीत्। वस्तुतः यात्रा एषा तु वैश्विक भूराजनीति सम्बद्धायाः अनिश्चिततायाः मध्ये भारतीय विदेशनीत्यां महनीय संरचनागत परिवर्तनस्य साक्षित्वम् अभजत इति वक्तुं शक्यम्। प्रधानमन्त्रिणः यात्रया एतया सिद्धम् अभवत् यत् भारतं साम्प्रतं संयुक्त राज्य अमेरिका देशं चीन देशं च अतिरिच्य स्वयं वैश्विक कूटनीतेः नवकेन्द्ररूपमाप्नोति इति। साइप्रस देशस्य राष्ट्रपतेः निकोस क्रिस्टोडोलाइड्स इत्यसौ चतुर्दिवसीय यात्राक्रमे भारतं समागतवान्। नवदिल्ल्याः विमानपत्तने तस्य औपचारिकं स्वागतम् अभवत्। अथ तत्रैव तस्मै गार्ड ऑफ ऑनर इत्येतत् विशिष्टं सम्माननम् अपि प्रदत्तं गतम्। केन्द्रीय मार्ग परिवहन राजमार्ग राज्यमन्त्री अजय टम्टा इत्यसौ साइप्रस देशस्य राष्ट्रपतेः सोत्साहम् अभिवादनं कृतवान्। ध्यातव्यमस्ति यद् अद्य राष्ट्रपतिः निकोस क्रिस्टोडोलाइड्स इत्यसौ प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य वाणिज्य निवेश रक्षा प्रविधि विषयेषु विशेषतः मन्त्रणां कुर्यात्। वस्तुतः साइप्रस देशस्य राष्ट्रपतेः एषा यात्रा भारत साइप्रस देशयोः समुचित सहभागितायाः उदाहरणत्वेन उच्यमाना अस्ति इति विशेषः।
दक्षिण कोरिया देशीय स्वप्रवासक्रमस्य अन्तिमे दिने ह्यः रक्षामन्त्री राजनाथसिंहः भारत दक्षिण कोरिया देशगतान् द्विपक्षस्तरीय दृढसम्बन्धान् सम्प्रकाश्य कथयत् यत् उभौ देशौ शान्ति स्थिरता सहयोगादिक्षेत्राणां पारस्परिकमूल्यानि प्रति सर्वथा प्रतिबद्धौ स्तः। इतः पूर्वं रक्षामन्त्री राजनाथसिंहः दक्षिण कोरिया देशस्य राजधान्यां नाम सियोल् नगर्यां भारतीयसमुदायमपि सम्बोधितवान्। तत्र असौ कथितवान् यत् अर्थशास्त्रिभिः अस्माकं विकासस्य प्रारूपं कल्याणकारी राजनीतेः नवीन प्रारूपत्वेन उच्यते, येन जनानां जीवनं समुचितं भवति इति। 12 वर्षेभ्यः पूर्वं न केनापि कल्पना कृता आसीत् यत् आगामि वर्षदशकं भारताय प्रभावपरिवर्तकं वर्षदशकं भवेत् इति। वस्तुतः 12 वर्षाणाम् अनन्तरं यत् परिवर्तनम् अभवत् तेन सिद्धं यत् भारतं विकसितभारतं निश्चयेन भविष्यति। न काचिदपि जगतः शक्तिः एतं सत्सङ्कल्पसमन्वितं प्रयासं रोद्धुं शक्नोति इति। हमारी सरकार के विकास के मॉडल को आज अर्थशास्त्री न्यू वेलफेयरिज्म यानी कल्याणकारी राजनीति का एक नया मॉडल कह रहे हैं, जिससे लोगों का जीवन बेहतर हो रहा है। 12 वर्ष पहले जब नरेंद्र मोदी जी ने भारत के प्रधानमंत्री के रूप में जब शपथ ली थी, तो साथियों शायद ही किसी ने कल्पना की होगी कि आने वाला डिकेड भारत के इतिहास में एक ट्रांसफॉर्मेटिव डिकेड होगा। 12 वर्षों के अंदर ट्रांसफॉर्मेशन हुआ है। उस आधार पर हमारे देश की जनता को भी पक्का यह विश्वास हो गया है कि भारत दुनिया के कुछ देशों की तरह अब डेवलप्ड नेशन बनकर रहेगा, विकसित भारत बनकर रहेगा। दुनिया की कोई ताकत अब भारत को रोक नहीं सकती। उत्तर प्रदेशे अद्य प्रभृति जनगणनायाः प्रथमचरणस्य समारम्भः भवेत्। जून मासस्य 20 दिनाङ्कं यावत् जनगणना कर्मणि तत्पराः प्रतिगृहं गत्वा गृहाणाम् अथ सम्बद्ध सौविध्यगत सूचनानां संग्रहणं कुर्युः इति अवधातव्य तथ्यम्। देशस्य अनेक राज्यानि प्रबलतरनिदाघलहर्याः प्रकोपे सततं दृश्यमानानि सन्ति। तावत् उत्तरप्रदेशे तापमानाङ्कनम् अत्यधिकम् अनुभूतं जातम्। विशेषतः बुन्देलखण्ड क्षेत्रे अत्यधिकतापमानेन जनाः पर्याकुलाः दृष्टाः। आगामि दिवसेषु अपि वस्तुतः निदाघलहर्याः प्रकोपः कथमपि न अल्पायितः स्यात् इति ऋतुविज्ञानविभागेन निर्दिष्टमस्ति। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ अनतिचिरमेव युवभ्यः टैलेंट हंट स्कीम हौसलों की उड़ान इत्येतस्याः योजनायाः समारम्भं कृतवती। तावत् एतस्यै योजनायै 16 वर्षदेशीयतः 35 वर्षदेशीयेभ्यः युवभ्यः निःशुल्कं पञ्जीकरणं समारब्धम् अभवत्। यूनां प्रतिभान्वेषणं 7 विधासु अथ 4 चरणेषु भविष्यति। दिल्ली टैलेंट हंट इत्येतस्याः प्रतियोगितायाः विजेतृभ्यः सार्ध-2 लक्षरूप्यकाणि प्रदत्तानि भवेयुः इति विशेषतः ज्ञातव्यतथ्यम्। मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ एतस्मिन् विषये उक्तवती यत् प्रत्येक युवजने प्रतिभा निहिता अस्ति, तावत् तस्याः प्रतिभायाः कृते अवसरः सर्जनीयः भवति इति। देश की राजधानी है दिल्ली और बहुत टैलेंट है यहाँ। हर राज्य के लोग यहाँ बसते हैं, अलग अलग कल्चर यहाँ पे है और सभी लोग इतने टैलेंटेड हैं कि उनको एक अच्छे प्लेटफॉर्म की आवश्यकता है। सरकार उन युवाओं के गली मोहल्लों तक, उन क्षेत्रों तक पहुँचेगी और उन तक अपनी इस पूरे के पूरे प्लान को लेके जाएगी जिसका नाम हौसलों की उड़ान दिया गया है। केन्द्र प्रशासनं पूर्वोत्तर दिग्वर्ति राज्यानां विकासार्थम् अथ तत्र कृषिकार्यस्य प्रवर्धनार्थं निरन्तरं कार्यं विदधाति। एतस्मिन्नेव क्रमे तावत् दिल्ल्यां केन्द्रीय पूर्वोत्तर क्षेत्र विकासमन्त्रिणा ज्योतिरादित्य सिन्धिया इत्येतेन सद्यः एव अरुणाचलप्रदेशस्य किवी इत्येतेन फलेन सम्बद्धम् अभियानम् अध्यन्तर्जालं सम्प्रवर्तितम्। एतेन हि अभियानेन अरुणाचलप्रदेशः किवी इत्येतस्य फलस्य उत्पादनक्षेत्रे अग्रगण्यः भवेत्, वैश्विकाभिज्ञानं च प्राप्नुयात्। एतस्मिन् अवसरे ज्योतिरादित्य सिन्धिया इत्यसौ अवदत् यत् मिशन किवी इत्येतस्य अभियानस्य लक्ष्यं किवी इत्यस्य फलस्य गुणवत्तावर्धनम्, उत्पादनस्य नूतनप्रविधिना सह योजनं, कृषकाणाम् आयद्विगुणीकरणं च अस्ति इति। भारतेन संयुक्तराष्ट्रसुरक्षापरिषदि आतङ्कवादविषयं समाश्रित्य अथ अफगानिस्तानदेशे जातं सामान्यजनानां हत्याप्रकरणं च आधृत्य
पाकिस्तानदेशः भृशं भर्त्सितः। एतेन साकमेव पाकिस्तानदेशस्य आरोपाः निराधाराः प्रोक्ताः भारतेन। संयुक्तराष्ट्रमञ्चे भारतस्य स्थायी प्रतिनिधि हरीश पर्वथानेनी इत्यसौ अकथयत् यत् नागरिकाणां विरुद्धं नरसंहारस्य अथ निर्दोषजनानां हत्याप्रकरणम् आलक्ष्य पाकिस्तानदेशस्य इतिहासः दीर्घकालिकः अस्ति। पाकिस्तानदेशेन दुरापादितायाः सशस्त्रहिंसायाः परिणामस्वरूपम् अफगानिस्तानदेशे सार्धसप्तशतसंख्याकानां नागरिकाणां मृत्युः अभवत् अथ नैके च तत्र व्रणिताः अपि अभवन्। एतस्मिन् परिदृश्ये भारतेन अफगानिस्तानदेशे शान्तिसुरक्षयोः बलं प्रददता आतङ्कवादं विरुध्य कठोरकार्याचरणविषये प्रोक्तम्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य ईरानदेशं विरुध्य कठोराचरणम् उक्तवान्। वस्तुतः असौ यत् संयुक्तराज्यामेरिकादेशः ईरानदेशे परमाणुविस्फोटकस्य निर्माणार्थं सहमतिं तु कथमपि नैव प्रयच्छेत् इति। संवर्धितस्य यूरेनियम् इत्येतस्य सङ्ग्रहणनाशार्थमपि तेन ईरानदेशः प्रबलतया सञ्चेतितः अस्ति। भारतस्य बैडमिण्टन् क्रीडिका अस्मिता चालिया इत्यसौ मलेशिया ओपन बैडमिण्टन् टूर्नामेण्ट् इत्येतस्याः प्रतियोगितायाः प्रागुपान्त्यचक्रे प्रविष्टा जाता अस्ति। प्रागुपान्त्यचक्रे मलेशिया देशस्य गोह जिन वेई इत्येताम् असौ वस्तुतः पराजितवती। अफगानिस्तानदलं विरुध्य अग्रिममासे समायोक्ष्यमाण क्रिकेट क्रीडाक्रमार्थं भारतीयं क्रिकेट दलं समुद्घुष्टं जातम्। क्रिकेट क्रीडायाः निकषस्पर्धार्थम् अथ एकदिवसीय शृङ्खलार्थं वस्तुतः भारतीयदलस्य घोषणा अनतिचिरमेव जाता। IPL इत्येतत् प्रथितसमायोजनात् परं जून मासस्य 6 दिनाङ्के अफगानिस्तानदलं विरुध्य एकाकिन्यै एव निकषस्पर्धायै भारतीय क्रिकेट दलं क्रीडाङ्गणे अवतरेत्। ततः जून मासस्य एव 14 दिनाङ्कात् स्पर्धात्रयान्विताम् एकदिवसीय शृङ्खलाम् अपि क्रीडितुं सन्नद्धं स्यात्। शुभमन गिल इत्येतस्य नेतृत्वे निकषैकदिवसीय शृङ्खलार्थं दलघोषणा जाता। तावत् जसप्रीत बुमराह इत्यसौ भविष्योन्मुखी प्रतियोगिताधिक्यम् आश्रित्य द्वाभ्यां दलाभ्यामेव निस्सारितः अस्ति। प्रिंस यादव इत्यसौ प्रथमवारं भारतीयदले समाविष्टः जातः। गुरनूर बरार, हर्ष दुबे इत्यसौ तावत् निकषस्पर्धार्थम् अथ च एकदिवसीय शृङ्खलार्थमपि प्रचितौ जातौ इति विशेषः। कन्दुकक्षेपकः मानव सुतार इत्यसोऽपि निकषस्पर्धार्थं चितः जातः अस्ति। भारत अफगानिस्तान दलयोः मध्ये स्पर्धात्रयान्वितायै एकदिवसीय शृङ्खलायै विराट कोहली, रोहित शर्मा, हार्दिक पाण्ड्या इत्येते अपि प्रचिताः जाताः। तावत् क्रिकेट क्रीडानुरागिभिः एतत् सर्वम् अवधेय तथ्यम्। हॉकी इंडिया इत्येतया भारतीय हॉकी क्रीडा संस्थया अपि ऑस्ट्रेलियादलं विरुध्य आगामी प्रतियोगितार्थं महिलादलस्य समुद्घोषणं सद्यः एव विहितमस्ति। ध्यातव्यमेतत् यत् भारतीयं महिलादलं मे मासस्य 26 दिनाङ्कात् 30 दिनाङ्कं यावत् पर्थ हॉकी क्रीडाङ्गणे चतुस्पर्धा समन्वितायाः प्रतियोगितायाः समायोजनम् उद्दिश्य क्रीडितुं सिद्धमस्ति। चतस्रः स्पर्धाः एताः मे मासस्य 26, 27, 29, 30 च दिनाङ्केषु समायोजिता भवेयुः। 22-2000 वर्षे समायोजिते राष्ट्रमण्डल क्रीडाक्रमे एशिया महाद्वीपीय क्रीडा समायोजने च भारतीय महिला हॉकी दलाय कांस्यपदक प्रापयित्री सलीमा टेटे इत्यसौ ऑस्ट्रेलियादलं विरुध्य आगामी प्रतियोगितार्थं भारतीयदलस्य नायिकात्वं निभालयेत्। तया सह सविता, सुशीला चानूप, पुखरामबम, लालरेम सियामी, नवनीत कौर इत्येतादृश्यः अनुभविन्यः क्रीडिकाः भवेयुः। एताः समेत्य सोनम हेनाबानो, लाल थम तलुंगी इत्येतादृश्यः स्वक्रीडाकौशलेन रोमाञ्चप्रापयित्र्यः अपि दले सम्मिलिताः सन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलम भूयात्।